लक्ष्मी विभक्ति वैभवस्तोत्रम् सुरेज्या विशाला सुभद्रा मनोज्ञा रमा श्रीपदा मन्त्ररूपा विवन्धा नवानन्दिनी विष्णुपत्नी सुनेत्रा सदा भावितव्या सहर्षप्रदा मा अच्युतां शङ्करां पद्मनेत्रां सुमां श्रीकरां सागरां विश्वरूपां मुदा सुप्रभां भार्गवीं सर्वं माङ्गल्यदां सन्नमाप्युत्तमां श्रेयसीं वल्लभां जयदया सुरवन्दितया जयी सुभगया सुदया च धनाधिपः नयदया वरद प्रियया वरः सततभक्तिनिजमग्नजनः सदा कल्याण्यै दात्रे सज्जना मोदनायै भूलक्षे मात्रे श्रीरवार्युद्भवायै सूक्ष्मायै मायै शुद्धगीतप्रियायै वन्दायै देवे चञ्चलायै नमस्ते न वै परा मातृसमा महाश्रियाः न वै परा धान्यकरी धनश्रियाः न वेद्मि चान्यां गरुडध्वजश्रियाः भयात् कालान् मूढजनाच्च पाहि मां सरसिजदेव्याः सुजनहितायाः मधुहनपत्न्याः ह्यमृतभवायाः ऋतुजनिकायाः स्थितमितमनस्याः जलधिभवायाः ह्यहमपि दासः मायां सुषमायां देव्यां विमलायां भूत्यां जनिकायां तृप्त्यां वरदायां गुर्व्यां हरिपत्न्यां गौण्यां वरलक्ष्म्यां भक्तिर्मम जैत्र्यां नीत्यां कमलायाम् अयि तापनिवारिणि वेदनुते कमलासने दुग्धसमुद्रसुते जगदम्ब सुरेश्वरि देवि वरे परिपालय मां जनमोहिनि मे।